Zoom, Iskoteko. Zoom, Iskoteko. मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासि लोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकं नमामि तं विनायकम् न ते कराति भीकरं नवोदितात्कवास्वरं न मत्सुरारि निर्जरं न ताधिकापदुत्तरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं नमामि तं विनायकम् समस्तलोकशङ्करं निरस्तदैत्यपुञ्जरं दरेतरोधरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरं नमामि तं विनायकम् चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं नमामि तं विनायकम् निकान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय चिन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततं नमामि तं विनायकम् महागणेश पञ्चरत्नमादरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगितामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमप्युपैति सोचिरा नमामि तं विनायकम् दुर्लभं विरागिलोकपूजितं सुरासुरै नमस्कृतं जरापमृत्युनाशकं गिरागुरुं श्रियाहरिं जयन्ति यत्पदार्चका नमामि तं गणाधिपं कृपाभयपयोनिधिं नमामि तं गणाधिपम् गिरीन्द्रजामुखाम्बुज प्रमोददानभास्करं कवीन्द्रवक्त्रमानताङ्गसंगवारणोद्यतं सरिसृपेशबद्धकोक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिं नमामि तं गणाधिपम् शुकादिमौनिवन्दितं गकारवाच्यमक्षरं प्रकाममिष्टदायिनं सकामनं रपन्तये चकासतं चतुर्भुजैर्विकासपद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपं नमामि तं गणाधिपम् नराधिपत्वदायकं स्वरादिलोकदा
प्रदायकम् ज्वरादिरोगवारकम् निराकृतासुरव्रजम् कराम्बुजोल्लसस्रुणिम् विकारशून्यमानसै हृदा सदा विभावितम् मुदा नमामि विघ्नपम् नमामि तम् गणाधिपम् क्षमापनोदनक्षमम् समाहितान्तरात्मना सुमादिभिः सदार्चितम् क्षमानिधिम् गणाधिपम् प्रमादवादिपूजितम् यमान्तकात्मसम्भवम् क्षमादिषट्गुणप्रदम् नमामि तम् विभूतये नमामि तम् गणाधिपम् गणाधिपस्य पञ्चकम् नृणामभीष्टदायकम् प्रणामपूर्वकम् जना पठन्ति ये बुधायुधा भवन्ति ते विदाम्बुरप्रथित वैभवा जवा चिरायुषोऽधिकश्रिय सुसूनवो न संशय नमामि तम् गणा